सूचनानुसारम् अय्यङ्काळी महाशयस्य जीवनचरितं रचयतु। सूचनाः: पिता अय्यः, माता माला, जन्मतिथिः 63,800 आगस्ट् 28, जन्मस्थलं वेङ्गानूर्, सोदराः चात्तः, गोपालः, वेलायुधः, वेलुकुट्टी, भगिन्यः कण्णा, चिन्ना, कुञ्ञी। साधुजनपरिपालनसङ्घम् 7,900। दिवङ्गतिः 1,40,900 जून् 18। महात्मा अय्यङ्कालिः साधुजनपरिपालने बद्धश्रद्धः आसीत्। अय्यङ्काळी महाशयः साधुजनानां विद्याभ्यासादिषु विद्यमानस्य अधिकाराणां प्राप्त्यर्थमेव सोऽयं श्रेष्ठः कृतप्रयत्नः इति सर्वे जानन्ति। एवं तिरस्कृतानाम् उन्नत्यर्थं कृतप्रयत्नः अय्यङ्काळी महाशयः 63,800 वर्षे आगस्त् मासस्य 28 दिनाङ्के तिरुवनन्तपुरस्थे वेङ्गानूर् देशे जनिमलभत। अस्य पिता अय्यः, माता माला च। चात्तः, गोपालः, वेलायुधः, वेलुकुट्टी इति 4 सोदराः, कण्णा, चिन्ना, कुञ्ञी इति 3 भगिन्यः च आसन्। तिरस्कृतानां समुद्धारणार्थम् अय्यङ्काळी महोदयेन 7,900 वर्षे साधुजनपरिपालनसङ्घं स्थापितम्। 1,40,900 वर्षे जून् मासस्य 18 दिनाङ्के अय्यङ्कालिः दिवङ्गतोऽभवत्।